అందరికీ ఉగాది శుభాకాంక్షలు. ఈ కొత్త విశ్వావసు నామ సంవత్సరం సందర్భంగా మరియు ముత్తుస్వామి దీక్షితర్ వారి 250 సంవత్సరాల జయంతి సందర్భంగా వారి కీర్తన వాతాపి గణపతిం భజేహం హంసధ్వని రాగం ఆదితాళంలో పాడబోతున్నాను. वातापि गणपतिं भजेऽहं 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 वाराणस्यं वाराणस्यं वरप्रदं श्रीवाराणस्यं वरप्रदं श्रीवाराणस्यं वरप्रदं श्रीवातापि गणपतिं भजेऽहं भूतादिसं सेवितचरणं भूतादिसं सेवितचरणं भूतादिसं सेवितचरणं भूतादिसं सेवितचरणं भूतभौतिकप्रपञ्चभरणं भूतादिसं सेवितचरणं भूतभौतिकप्रपञ्चभरणं वेदरागिणं विनुदयोगिनं वेदरागिणं विनुदयोगिनं वेदरागिणं विनुदयोगिनं विश्वकारणं विघ्नवारणं वेदरागिणं विनुदयोगिनं विश्वकारणं विघ्नवारणं वातापि गणपतिं भजेऽहं वाराणस्यं वरप्रदं श्रीवातापि गणपतिं भजेऽहं कुम्भसम्भव मुनिवर प्रपूजितं त्रिकोणमध्यगतं मुरारि प्रमुखाद्युपासितं मूलाधार क्षेत्रस्थितं परारि चत्वारि वागात्मकं परारि चत्वारि वागात्मकं
प्रणवास्वरूप वक्रतुण्डं प्रणवास्वरूप वक्रतुण्डं निरन्तरं निखिलचन्द्रखण्डं निजवामकरविद्रुतेष्टुदण्डं निरन्तरं निखिलचन्द्रखण्डं निजवामकरविद्रुतेष्टुदण्डं कराम्बुजपाशबीजापुरम् कराम्बुजपाशबीजापुरं कलुषविदूरं भूताकारं कराम्बुजपाशबीजापुरं कलुषविदूरं भूताकारं हरादिगुरुगुहतोषितबिम्बं हंसध्वनिभूषितहेरम्बं हरादिगुरुगुहतोषितबिम्बं हंसध्वनिभूषितहेरम्ब पादापि गणपतिं भजे हम वारणास्यं वरप्रदं श्री पादापि गणपतिं